ॐ परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। सञ्जय उवाच तं तदा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलम् इदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैप्यं मास्मकमः पार्थ नैदत्वैवुपपद्यते सूत्रं हृदयदौर्बल्यं त्यक्तोदिष्ट परन्तप। अर्जुन उवाच कथं भीष्ममहं संज्ञे द्रोणं च मधुसूदन इक्षुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। गुरोन् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमभीकलोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिक्तान् न चैतद्विद्मकदरन्नो करीयो यत्वा जयेम यदि वा नो जयेयुः यान्येव हत्वा न जिजीविषामः देवस्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषो भगवतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यश्रेयोस्यान्निश्चितं ब्रूहिदन्मे शिष्यस्तेऽहं चादिमां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्चोऽहम् उच्चोक्षणम् इन्द्रियाणाम् अवाप्य भूमावसपत्नमृतं राज्यं सुराणामभिशाधिपत्यम्। सञ्जय उवाच एवमुक्त्वा हृषीकेशं कुटाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीबभूवः। तम् उवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच असोऽस्यानन्वसोऽसस्त्वं प्रज्ञावादांश्च भाषसे कदासु न गदासूंश्च नानुशोसन्ति पण्डिताः न त्येवाहं जादुनाशं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयं अधः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तदा देहान्ध्रप्राप्तिः धीरस्तत्र न मुह्यति मात्रा सुपर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आहमावायुनो नित्याः तां स्थितिक्षस्व भारत यं हि न वियद्यन्ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासदो विद्यधो भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वम् इदं ततं विनाशम् अव्ययस्यास्य
न कच्चित् कर्तुमर्हसि अन्धवन्द इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्मात्युत्यस्व भारत ययेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ द्वौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं ययेनम् अजमव्ययं कथं सत्पुरुषः पार्थ कं खादयति हन्तिकम् वासांसि जीर्णानि यदा विहाय नवानि गृह्णानि नरोपराणि तदा शरीराणि विहाय जीर्णान् अन्यासि संयाति नवानि देहि नैनं चिन्तन्ति शस्त्राणि नैनं दगति भावगः न चैनं क्लेत्यन्त्यापो न शोषयति मारुतः अच्छेत्यम् अदक्योऽयम् अक्लेत्यो शोष्य एव च नित्यसर्वगतस्थाणुरचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते तस्मादेवं विदित्वैनं नानुशोषितुमर्हसि अदक्षैनं नित्यजातं नित्यं वा मन्यसे मृतं तदा भित्वं महाबाहो नैनं शोषितुमर्हसि जातस्य हि तृत्वो मृत्यु ध्रुवं जन्म मृतस्य च तस्मात् अपरिहार्येते न त्वं शोषितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमत्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आचर्यवत् पश्यति कच्चिदेनम् आचर्यवत् वदति तदैव चान्यः आचर्यवच्चैनम् अन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कचित् देहि नित्यम् अवेद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोषितुमर्हसि स्वधर्मम् अभिसावेश्य न विकम्पितुमर्हसि धर्म्यातियुक्ताश्रयोऽन्यत् क्षत्रियस्य न विद्यते यत्रुच्यासोपपन्नं स्वर्गद्वारामभावृतं सुखिन क्षत्रिया पार्थ लभन्ते युक्तं ईदृशम् अदक्षे त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चाभिभूतानि कथयिष्यन्ति देव्ययां सम्भावितस्य सा कीर्तिर्मरणात्तदिरुच्यते भयात् रणातु परतं मंस्यन्ते द्वामहारताः येषां सत्त्वं बहुमदो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति दवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःख
दुःखदरं नु किं हदो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मात्तिष्ठ कौन्तेय युक्ताय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युक्ताय युष्यस्व नैवं पापमवाप्स्यसि।